विशोधयेत्तस्माकृतमन्यैर्बाह्यशोधनैः भावतः संविशुद्धा स्वर्गं मोक्षं च विन्दते। संस्कृतप्रेमिणः मे श्रोतारः, शास्त्रगतानि प्रियवाक्यानि समाश्रित्य एषाहं निधिः तिवारी सर्वान् श्रोतॄन् प्रति स्वकीयं स्नेहपूर्वकं नमनं समर्पयामि। प्रियमित्राणि, अपवर्गस्य प्राप्तये भारतीय सनातनधर्मे नैके उपायाः उल्लिखिताः वर्तन्ते। एतदर्थं नैकानि शास्त्राण्यपि विरचितानि मनीषिभिः। शास्त्रेषु उपनिबद्धानि सुभाषितवाक्यानि अस्मान् निश्चप्रचं प्रेरयन्ति इति भवन्तः जानन्ति। एकम् अवबोधगम्यं सुभाषितम् आदाय अत्रागतः अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। अमृतं चैव मृत्युश्च द्वयं देह प्रतिष्ठितं मोहादापद्यते मृत्युः सत्येनापद्यते मृतम्। अर्थात अमरता और मृत्यु दोनों एक ही शरीर में निवास करती हैं। मोह से मृत्यु प्राप्त होती है और सत्य से अमरत्व। श्रोतारः, भगवत्कृपा प्राप्तये साधुभिः अनेके मार्गाः अन्वेषिताः। तेषु मार्गेषु अन्यतमास्ति देवतास्तुतिः। ताम् एकां स्तुतिं स्वीकृत्य अत्र उपस्थिता विद्यते अस्मदीया सहयोगिनी निधिः झा। कमलाकुचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। सचतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमणे शरणागत वत्सल सारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधशतैः भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। प्रियाः बान्धवाः, सांसारिक ज्ञानावाप्तये देशविदेशयोः समसामयिकघटनाः महत्वपूर्णाः निगद्यन्ते। घटनाभिः विना ज्ञानम् अर्धं प्रकल्पितम्। तावत् सुषमा कुमारी एताः घटनाः श्रावयति। आयान्तु मिलित्वा शृणुमो वयम्। भारत अमेरिका उभौ देशौ सप्ताहात्मकीय द्विपाक्षिक व्यापार सन्धिपत्रे चर्चां सम्पाद्य प्रारम्भिक पदक्षेपाय पत्रमेकम् अंकितम्। विदेशमन्त्रिणा डॉ एस जयशंकरेण प्रोक्तं यत् पूर्वोत्तर क्षेत्राणि देशस्य प्रमुख नीतिषु केन्द्ररूपेण विराजन्ते। भारतदेशेन वक्फ संशोधन विधि अधिनियमे प्रेरित निराधार टिप्पणीनां कृते पाकिस्तान देशस्य आलोचना विहिता। विदेशमन्त्रालयेन प्रोक्तं यत् पाकिस्तान देशस्य भारतदेशस्य आन्तरिक प्रकरणेषु पदक्षेपकरणस्य कोऽपि अधिकारः नास्ति। प्रवर्तमान वित्तवर्षाय कृते राष्ट्रिय जलमार्गेषु वस्तु यातायातं 14.55 कोटि टनमितस्य उच्चतम स्तरं सम्प्राप्तम्। लक्ष्यभेद प्रतियोगितायां भारतदेशस्य सुरुचि सिंहेन देशे ISSF इति विश्वचषक अभियाने प्रथमदिवसे स्वर्णपदकम् अर्जितम्। शोभनम् उक्तं भवत्या। साम्प्रतं वयम् अग्रे सरामः ज्ञानविज्ञान प्रभागं प्रति, यत्र अस्माकं सहयोगी सुरेशचन्द्र शर्मा दिल्ली विश्वविद्यालयस्य श्यामाप्रसाद मुखर्जी महाविद्यालये संस्कृत विभागाध्यक्षचरेण अमितकुमार शर्मा महोदयेन सह दर्शनशास्त्रगतान् विविधान् आयामान् साक्षात्कार संवादत्वेन साधयति। ततः परम् आगच्छन्तु ज्ञानप्रवाहे एतस्मिन् निमज्जाः भवामो वयम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। प्रियाः सुरभारती समुपासकाः श्रोतृवर्याः,
अतीव हर्षस्य विषयः यत् आकाशवाण्याम् अस्माभिः सह संवादाय अद्य विराजन्ते दिल्ली विश्वविद्यालयान्तर्गतं श्यामा प्रसाद मुखर्जी महाविद्यालये एसोसिएट प्रोफेसर इति पदम् अलङ्कुर्वाणाः आचार्याः डॉक्टर अमित कुमार शर्म महोदयाः शर्म महाभागानां हर्षातिरेकाभिनन्दनवचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च वर्तामहे। सर्वेभ्यो नमो नमः। महोदयाः, संवाद प्रभागस्य एतस्य प्रथमे अंशे प्रश्नः यत् सामान्यजनेभ्यः दर्शन इति पदं बहु गभीरं प्रतिभाति। महोदयाः, अतः श्रोतारः सामान्यरूपेण ज्ञातुमिच्छन्ति यत् दर्शन इति शब्दस्य कोऽर्थः। सामान्यरूपेण यथा भवद्भिः उक्तं यत् दर्शन शब्दः अतीव गभीरः वर्तते, तर्हि अहं वक्तुमिच्छामि यत् अस्माकं जीवनस्य प्रत्येक पक्षे दर्शनं विद्यमानमस्ति। प्रत्येकस्मिन् क्षेत्रे दर्शनं विद्यमानमस्ति। सामान्य अर्थः दर्शनस्य वर्तते दृश्यते अनेन इति दर्शनम्। वयं मनुष्याः, मननात् मनुष्याः, अस्माभिः चिन्तनं क्रियते, विचारः क्रियते, यत्किमपि वैज्ञानिकरीत्या कस्मिन् विषये, तार्किकरीत्या कस्मिन्नपि विषये यत्किमपि अध्ययनं क्रियते, अहं मन्ये तत् सर्वमेव दर्शनमेव वर्तते। बहु समीचीनं महोदयाः। सम्प्रति प्रश्नः यत् दर्शनस्य अध्ययनक्षेत्रं किं वर्तते, श्रोतारः ज्ञातुमिच्छन्ति। दर्शनस्य क्षेत्रं बहु विस्तृतं वर्तते, परमहं संक्षेपरूपेण किञ्चित् वच्मि। दर्शनस्य क्षेत्रं त्रिप्रकारेण अध्ययनं कर्तुं शक्यते, प्रख्यापितुं कर्तुं शक्यते। आम् आम्। तत्त्वमीमांसा, ज्ञानमीमांसा, आचारमीमांसा च एतत् दर्शनस्य क्षेत्रं वर्तते। तर्हि प्रथमः पक्षः वर्तते तत्त्वमीमांसा। तत्त्वमीमांसा का वर्तते? यथा एतत् अस्माकं समक्षं वर्तते एतत् ध्वनिविस्तारक यन्त्रम्, अस्य निर्माणं कथं जातम्, के कानि तत्त्वानि अस्य निर्माणं कुर्वन्ति, एतत् तत्त्वमीमांसा वर्तते। एवमेव अस्य जगतः निर्माणं कथं जातं, कानि तत्त्वानि सन्ति येषां साहाय्येन जगतः निर्माणं जातम्, एकतत्त्वेन, तत्त्वद्वयेन, बहुतत्त्वेन वा, एतत् या सर्वा चर्चा जायते तत् वर्तते तत्त्वमीमांसा। अत्र विचारद्वयं वर्तते। केचन मन्यन्ते यत् एतत् सर्वं जगत् यत् वर्तते तत् वास्तविकमस्ति, यथार्थमस्ति। केचन मन्यन्ते यत् एतत् सर्वं यत् वर्तते तत् मानसिक कल्पना वर्तते, चेतनायाः कल्पना वर्तते। ये मन्यन्ते यत् एतत् सर्वं सत्यमस्ति ते यथार्थवादिनः उच्यन्ते। यैः मन्यते यत् एतत् चेतनायाः कल्पना वर्तते, बहिः किमपि न वर्तते, ते तु विज्ञानवादिनः वर्तन्ते। केचन मध्येपि आगच्छन्ति। तैः मन्यते यत् तत्त्वं तु किमपि तत्त्वं तु वर्तते, परं तत्त्वस्य प्रतीतिः तथा रूपेण अस्माभिः न अनुभूयते यथा तस्य स्थितिः अस्ति। माध्यमिकी स्थितिः यथा वास्तविकमपि काल्पनिकमपि। वास्तविकं यथा अद्वैत वेदान्तः शंकराचार्यस्य अद्वैत वेदान्तः ब्रह्मणः सत्तां स्वीकरोति। ब्रह्म सत्यं वदति, जगत् मिथ्यां वदति। ब्रह्म सत्यं जगत् मिथ्यां। ब्रह्म एव जगत् रूपेण, ब्रह्म अस्ति परं तत् जगत् रूपेण प्रतिभाति। तस्य प्रतीतिर् ब्रह्मणः प्रतीतिर् जगत् रूपेण भवति। तर्हि एते न तु एते वदन्ति यत् सर्वं यथार्थं वर्तते, न तु एते वदन्ति यत् सर्वं काल्पनिकम् अस्ति। ब्रह्म वास्तविकम् अस्ति, परं जगत् तस्य प्रतीतिः अस्ति। एषा चर्चा यद् भवति तत्त्वमीमांसा अन्तर्गतम् आयाति। अन्यः पक्षः वर्तते ज्ञानमीमांसा। ज्ञानमीमांसा किम्? तर्हि यदि तत्त्वनिर्णयः जातः तर्हि प्रश्नः उदेति यत् किमपि तत्त्वं वर्तते तस्य ज्ञानं कथं भवति।
यद माध्यमेन तस्य ज्ञानं भवति तत् ज्ञानमीमांसा। प्रमाणमीमांसा इति उच्यते। केचन एकं प्रमाणं स्वीकुर्वन्ति, केचन प्रमाणद्वयं, केचन बहुप्रमाणानि स्वीकुर्वन्ति। एतदतिरिक्तं ज्ञानमीमांसान्तर्गतं किं यथार्थानुभवः कः, अयथार्थानुभवः कः, मिथ्याप्रतीतिः का वर्तते, एतादृशाः सर्वे प्रश्नाः ज्ञानमीमांसान्तर्गतम् आयान्ति। प्रामाण्यवादः अपि ज्ञानमीमांसायाः अन्तर्गतम् आयान्ति। ज्ञानस्य का प्रक्रिया, यद् मनोविज्ञान मध्येपि अध्ययनं क्रियते तत् साइकोलॉजी इति तत् सर्वम् आयाति। ज्ञानस्य का प्रक्रिया, स्मृतिः कः, किं किं भवति, एतत् सर्वम् आयाति। अन्यः पक्षः अस्ति आचारमीमांसा। एषः पक्षः अतीव महत्वपूर्णः। वयं वैज्ञानिक रूपेण बहु उन्नतिं कृतवन्तः अस्मिन् समये, परं यदि आचरणस्य ध्यानं न क्रियते तर्हि जगतः स्थितिः कथं भविष्यति। तर्हि कः शुभ अशुभ कर्म सिद्धान्तः कः वर्तते, एतत् अतिरिक्तम् अस्माभिः सामाजिक कल्याणाय कथम् आचरणीयम्, धर्म अर्थ काम मोक्ष इति चतुर्णां पुरुषार्थानां सम्यक् पालनं कथं भवेत्, एतत् सर्वम् आचारमीमांसान्तर्गतम् आयाति। बहु सम्यक् महोदयाः। सम्प्रति श्रोतारः ज्ञातुमिच्छन्ति यत् वर्तमाने समये दर्शनस्य का उपयोगिता वर्तते। दर्शनस्य उपयोगिता बहु उपयोगिता वर्तते। वर्तमान समये भवन्तः जानन्ति यत् एतस्मिन् समये जनाः बहु खिन्नाः सन्ति, जनानां जीवने बहु समस्याः सन्ति, एतेषां मानसिक समस्याः अपि सन्ति। एतासां सर्वासां समस्यानां दर्शनेन भवितुम् अर्हति। अहं कथयामि, दर्शनं समस्यानां समापनं न करोति, परं दर्शनं समस्यानां सहने साहाय्यं प्रददाति। ये जनाः दार्शनिकाः सन्ति, अहं मन्ये ते कदापि आत्महत्याम् आत्महननं न करिष्यन्ति। भवद्भिः कदापि वर्तमाने समये औषधिरूपेण दर्शनम् इति औषधिरूपेण दर्शनं वर्तते। सैद्धान्तिक पक्षः दर्शनस्य, व्यावहारिक पक्षः, द्वयोः अपि। बहु समीचीनं महोदयाः। संवाद प्रभागस्य एतस्य अन्तिमे अंशे प्रश्नः यत् आर्टिफिशियल् इंटेलिजेंस इति कृत्रिम बुद्धिमत्ता क्षेत्रे संस्कृतस्य दर्शनस्य वा का भूमिका भवितुमर्हति। बहु उत्तमः प्रश्नः अस्ति। अयं कालः कृत्रिम बुद्धिमत्तायाः आर्टिफिशियल् इंटेलिजेंस इत्यस्य वर्तते। भवन्तः जानन्ति यत् किमपि डेटा संगणकाय दीयते तद् गृहीत्वा एव आर्टिफिशियल् इंटेलिजेंस कृत्रिम बुद्धिमत्ता कार्यं करोति। तर्हि पाश्चात्यदेशैः इदानीं सामग्री प्रदीयते, तर्हि अस्माकं विचाराः बौद्धिक आर्टिफिशियल् इंटेलिजेंस द्वारा न गृह्यते। यदि वयम् अस्माकं नैतिक विचारान्, दार्शनिक सिद्धान्तान् तत्र स्थापयिष्यामः तर्हि अस्माकं संस्कृतेः अनुसारम्, अस्माकं देशस्य रीतिनीति अनुसारम् आर्टिफिशियल् इंटेलिजेंस बौद्धिक कार्यं करिष्यति। बहु समीचीनं महोदयाः। अद्य भवद्भिः दर्शनम् अधिकृत्य प्रख्यापितैः विद्वद्वचोभिः वयं धन्याः। आकाशवाणी पक्षतः पौनः पुण्येन भवद्भ्यः हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। नमस्कारः। भवन्तः माम् आहूतवन्तः अस्य कृते अहं सर्वेभ्यः आकाशवाण्याः ये केऽपि कार्यकर्तारः, कर्मचारिणः, भवादृशाः संस्कृतानुरागिणः सन्ति, तान् सर्वान् प्रति अहं भूयः कृतज्ञतां ज्ञापयामि। एषः भवतः प्रयासः बहु सराहनीयः, प्रशंसनीयः च वर्तते। धन्यवादाः। जयतु भारतं, जयतु संस्कृतम्। जयतु भारतं, जयतु संस्कृतम्। रमणीयः एषः संवादः। श्रोतृगणाः, अधुना संस्कृत दिग्दर्शन प्रभागे जतिन शर्मणा प्रस्तूयन्ते संस्कृत संसारस्य विविधाः क्रियाकलापाः।
योगतन्त्रागम केन्द्रस्य सहैव श्रीलालबहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य च संयुक्त तत्त्वावधाने एप्रिल मासस्य 15 दिनाङ्के एकदिवसात्मिका अन्ताराष्ट्रिय आगमशास्त्र व्याख्यानमाला सुसम्पन्ना। अत्रावसरे धर्ममार्ग प्रवर्तकानां प्रपञ्चविचारसार पारंगतानाम् अनन्तश्री विभूषितानां श्रीपरानन्द तीर्थ स्वामिपादानां दिव्य सन्निधौ एषा व्याख्यानमाला समारभत। तत्र विश्वविद्यालयस्य माननीयः कुलपतिः प्रोफेसर मुरली मनोहर पाठक वर्यः आगमशास्त्रस्य निगूढतत्त्वानां रहस्योद्घाटनपूर्वकं सहैव सर्वानपि श्रोतृवृन्दान् अध्यात्मदीपेन प्रदीपयन् सत्रस्यास्य पर्यवसानं समुद्घोषितम्। समीचीनतया प्रतिपादितं भवता। अस्तु तावत् बालाः भवतां कृतेऽपि कथम् अस्माभिः विस्मर्यते बालवल्लरी भागः। अद्य वानरस्य चातुर्यम् इत्येतां कथाम् अवलम्ब्य समुपस्थिता वर्तते अस्मदीया सहयोगिनी साधना शर्मा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः वर्तते वानरस्य चातुर्यम्। नदीतटे एकस्मिन् जम्बूवृक्षे एकः रक्तमुखः वानरः वसति स्म। सः जम्बूफलानि खादति स्म। नद्याः जले एकः मकरः तस्य मित्रम् आसीत्। एकदा मकरः स्वपत्न्यै जम्बूफलानि अयच्छत्। मधुराणि जम्बूफलानि खादित्वा मकरी प्राह, मधुराणि फलानि सन्ति। इमानि खादित्वा वानरस्य हृदयं मधुरं स्यात्, तर्हि आनय तस्य मित्रस्य हृदयम्। मकरः तीरम् आगत्य वानरम् अवदत्, बन्धो, तव भ्रातृजाया त्वां गृहे निमन्त्रयति। अहं त्वां पृष्ठे धृत्वा गृहं नेष्यामि। वानरः तथा अकरोत्। नदी मध्ये आनीय मकरः वानरम् अवदत्, मित्र, मम पत्नी तव मधुरं हृदयं खादितुमिच्छति। वानरः उक्तवान्, हृदयं तु वृक्षस्य कोटरे निहितम्, अतः मां तत्र नय, येन स्वहृदयम् आनीय स्वभ्रातृजायां तोषयामि। मूर्खः मकरः वानरं पुनः वृक्षस्य समीपम् आनयत्। वानरः उत्प्लुत्य वृक्षम् आरुह्य अवदत्, धिक् मूर्ख, त्वं मित्रेण सह विश्वासघातम् अकरोः। आवयोः मैत्री समाप्ता। अत एव बालाः, विपत्तौ धैर्यं न त्यक्तव्यम्। अपरिचितैः सह सुविचार्य मैत्री करणीया। मैत्र्याः आदरम् अपि कुर्वन्तु। प्रियाः बान्धवाः, एकं भारतं श्रेष्ठं भारतमिति अनुभागं स्वीकृत्य आगतोऽस्ति दीपकः सौलङ्की, यो हि भिन्नानि भाषागतवैशिष्ट्यानि कथयन्ति। मिलित्वा शृणुमो वयम्। बिना प्रयोग के सारा ज्ञान भार के समान व्यर्थ हो जाता है। हिंदी। ज्ञानम भारः क्रियाम विना। संस्कृत। उपयोग विना બધું જ્ઞાન બોજની જેમ અકામું બની જાય છે। ગુજરાતી। પ્રયોગ ছাড়া সমস্ত জ্ঞান বোঝার মতো অকেজো হয়ে যায়। বাংলা। अन्वयम लेकुंडा अन्नी ज्ञानम भारन लागा निरुपयोग गंगा मारतुंडी। तेलुगु। प्रयोग बिना को सबय ज्ञान बोझ जस्ते बेकार हुंछा। नेपाली। संक्षिप्त और सारगर्भित तरीके से बोलना ही वाक्पटुता है। हिंदी। मितम च सारम च वचो ही वाग्मिता। संस्कृत। संक्षिप्तમાં અને મુદ્દા સુધી બોલવું એ જ વાક્પટુતા છે। ગુજરાતી। সংক্ষিপ্ত এবং সারমর্মের সাথে কথা બોલાય વાગ્મિતા। બાંગ્લા। ક્લુપ્તંગા મરિયુ વિષયાનિકી તગ્ગટ્ટુગા માટલાદટમ વાગ્ધટી। તેલુગુ। संक्षिप्त र विषय वस्तुમાં બોલનું भनेको वाक्पटुता हो। नेपाली। मित्राणि, समापन वेलायाः प्रागेव अहं निवेदयामि यत् भवन्तः सर्वे स्वकीयं विचारं nsdsanskrit@gmail.com इत्येतस्मिन् अणुसङ्केते प्रेषयन्तु कृपया। आगामिनि रविवासरे अस्मिन्नेव समये पुनः एकदा नवीनं क्षणं समादाय उपस्थिताः भविष्यामो वयं। तावत्पर्यन्तं नमो नमः। जयतु संस्कृतं, जयतु भारतम्।